श्रीकमलास्तोत्रम्। श्रीशङ्कर उवाच। अथातः सम्प्रवक्ष्यामि लक्ष्मीस्तोत्रमनुत्तमम्। पठनात् श्रवणाद्यस्य नरो मोक्षमवाप्नुयात्। गुह्याद्गुह्यतरं पुण्यं सर्वदेव नमस्कृतम्। सर्वमन्त्रमयं साक्षात् शृणु पर्वतनन्दिनी। अनन्तरूपिणी लक्ष्मीरपारगुणसागरी। अणिमादिसिद्धिदात्री शिरसा प्रणमाम्यहम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभापरा। आद्या आनन्ददात्री च शिरसा प्रणमाम्यहम्। इन्दुमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी। इच्छामयी जगन्मातः शिरसा प्रणमाम्यहम्। उमा उमापतेस्त्वन्तु ह्युत्कण्ठाकुलनाशिनी। ऊर्वीश्वरी जगन्मातार्लक्ष्मीदेवी नमोऽस्तु ते। ऐरावतपतिपूज्या ऐश्वर्याणां प्रदायिनी। औदार्यगुणसम्पन्ना लक्ष्मीदेवी नमोऽस्तु ते। कृष्णवक्षस्थिता देवी कलिकल्मषनाशिनी। कृष्णचित्तहरा कर्त्री शिरसा प्रणमाम्यहम्। कन्दर्पदमना देवी कल्याणी कमलानना। करुणार्णवसम्पूर्णा शिरसा प्रणमाम्यहम्। कञ्जनाक्षी खगनासा देवी खेदविनाशिनी। खञ्जरीटगतिश्चैव शिरसा प्रणमाम्यहम्। गोविन्दवल्लभा देवी गन्धर्वकुलपावनी। गोलोकवासिनी मातः शिरसा प्रणमाम्यहम्। ज्ञानदा गुणदा देवी गुणाध्यक्षा गुणाकरी। गन्धपुष्पधरा मातः शिरसा प्रणमाम्यहम्। घनश्यामप्रिया देवी घोरसंसारतारिणी। घोरपापहरा चैव शिरसा प्रणमाम्यहम्। चतुर्वेदमयी चिन्त्या चित्तचैतन्यदायिनी। चतुराननपूज्या च शिरसा प्रणमाम्यहम्। चैतन्यरूपिणी देवी चन्द्रकोटिसमप्रभा। चन्द्रार्कनखरज्योतिर्लक्ष्मीदेवी नमाम्यहम्। चपला चतुराध्यक्षी चरमे गतिदायिनी। चराचरेश्वरी लक्ष्मी शिरसा प्रणमाम्यहम्। छत्रचामरयुक्ता च छलचातुर्यनाशिनी। छिद्रौघहारिणी मातः शिरसा प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। जयप्रदा जानकी च शिरसा प्रणमाम्यहम्। जानकीशप्रिया त्वं हि जनकोत्सवदायिनी। जीवात्मनाञ्च त्वं मातः शिरसा प्रणमाम्यहम्। झिञ्जीरवस्वना देवी झञ्झावातनिवारिणी। झर्झरप्रियवाद्या च शिरसा प्रणमाम्यहम्। टङ्ककदायिनी त्वं हि त्वं च टक्काररूपिणी। ढक्कादिवाद्यप्रणया डम्फवाद्यविनोदिनी। ढमरुप्रणया मातः शिरसा प्रणमाम्यहम्। तप्तकाञ्चनवर्णाभा त्रैलोक्यलोकतारिणी। त्रिलोकजननी लक्ष्मी शिरसा प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि तापत्रयनिवारिणी। त्रिगुणधारिणी मातः शिरसा प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तीर्थमूलपदद्वया। त्रिकालज्ञा त्राणकर्त्री शिरसा प्रणमाम्यहम्। दुर्गतिनाशिनी त्वं हि दारिद्र्यापद्विनाशिनी। द्वारकावासिनी मातः शिरसा प्रणमाम्यहम्। देवतानां दुराराध्या दुःखशोकविनाशिनी। दिव्याभरणभूषाङ्गी शिरसा प्रणमाम्यहम्। दामोदरप्रिया त्वं हि दिव्ययोगप्रदर्शिनी। दयामयी दयाध्यक्षी शिरसा प्रणमाम्यहम्। ध्यानातीता धराध्यक्षा धनधान्यप्रदायिनी। धर्मदा धैर्यदा मातः शिरसा प्रणमाम्यहम्। नवगोरोचना गौरी नन्दनन्दनगेहिनी। नवयौवनचार्वङ्गी शिरसा प्रणमाम्यहम्। नानारत्नादिभूषाढ्या नानारत्नप्रदायिनी नितम्बिनी नलिनाक्षी लक्ष्मीदेवी नमोऽस्तु ते। निधुवनप्रेमानन्द निराश्रयगतिप्रदा निर्विकारा नित्यरूपा लक्ष्मीदेवी नमोऽस्तु ते। पूर्णानन्दमयी त्वं हि पूर्णब्रह्म सनातनी पराशक्तिः पराभक्तिर्लक्ष्मीदेवी नमोऽस्तु ते। पूर्णचन्द्रमुखी त्वं हि परानन्दप्रदायिनी परमार्थप्रदा लक्ष्मी शिरसा प्रणमाम्यहम्। पुण्डरीकाक्षिणी त्वं हि पुण्डरीकाक्षगेहिनी पद्मरागधरा त्वं हि शिरसा प्रणमाम्यहम्। पद्मा पद्मासना त्वं हि पद्ममालाविधारिणी प्रणवरूपिणी मातः शिरसा प्रणमाम्यहम्। फुल्लेन्दुवदना त्वं हि फणिवेणी विमोहिनी फणिशायि प्रिया मातः शिरसा प्रणमाम्यहम्। विश्वकर्त्री विश्वभत्री विश्वत्रात्री विश्वेश्वरी विश्वाराध्या विश्वबाह्या लक्ष्मीदेवी नमोऽस्तु ते। विष्णुप्रिया विष्णुशक्तिर्बीजमन्त्रस्वरूपिणी वरदा वाक्यसिद्धा च शिरसा प्रणमाम्यहम्। वेणुवाद्यप्रिया त्वं हि वंशीवाद्यविनोदिनी विद्युद्गौरी महादेवी लक्ष्मीदेवी नमोऽस्तु ते। भुक्तिमुक्तिप्रदा त्वं हि भक्तानुग्रहकारिणी भवार्णवत्राणकर्त्री लक्ष्मीदेवी नमोऽस्तु ते। भक्तप्रिया भागीरथी भक्तमङ्गलदायिनी भयदा भयदात्री च लक्ष्मीदेवी नमोऽस्तु ते। मनोभीष्टप्रदा त्वं हि महामोहविनाशिनी मोक्षदा मानदात्री च लक्ष्मीदेवी नमोऽस्तु ते। महाधन्या महामान्या माधवा मनमोहिनी मुखरा प्राणहन्त्री च लक्ष्मीदेवी नमोऽस्तु ते। यौवनपूर्णसौन्दर्या योगमाया योगेश्वरी युग्मश्रीफलवृक्षा च लक्ष्मीदेवी नमोऽस्तु ते। युग्माङ्गदविभूषाढ्या युवतीनां शिरोमणि यशोदासुतपत्नी च लक्ष्मीदेवी नमोऽस्तु ते। रूपयौवनसम्पन्ना रत्नालङ्कारधारिणी राकेन्दुकोटिसौन्दर्या लक्ष्मीदेवी नमोऽस्तु ते। रमा रामा रामपत्नी राजराजेश्वरी तथा राज्यदा राज्यहन्त्री च लक्ष्मीदेवी नमोऽस्तु ते। लीला लावण्यसम्पन्ना लोकानुग्रहकारिणी ललना प्रीतिदात्री च लक्ष्मीदेवी नमोऽस्तु ते। विद्याधरी तथा विद्या वसुधा त्वं हि वन्दिता विन्ध्याचलवासिनी च लक्ष्मीदेवी नमोऽस्तु ते। शुभ्रकाञ्चनगौराङ्गी शङ्खकङ्कणधारिणी शुभदाशीलसम्पन्ना लक्ष्मीदेवी नमोऽस्तु ते। षट्चक्रभेदिनी त्वं हि षडैश्वर्यप्रदायिनी षोडशी वयसा त्वं हि लक्ष्मीदेवी नमोऽस्तु ते। सदानन्दमयी त्वं हि सर्वसम्पत्तिदायिनी संसारतारिणी देवी शिरसा प्रणमाम्यहम्। सुखेशी सुखदा देवी सुन्दरी सुमनोरमा सुरेश्वरी सिद्धिदात्री शिरसा प्रणमाम्यहम्। सर्वसङ्कटहन्त्री त्वं सत्यसत्त्वगुणन्विता सीतापतिप्रिया देवी शिरसा प्रणमाम्यहम्। हेमाङ्गिनी हास्यमुखी हरिचित्तविमोहिनी हरिपादप्रिया देवी शिरसा प्रणमाम्यहम्। क्षेमङ्करी क्षमाधात्री क्षौमवासविधारिणी क्षीणमध्या च क्षेत्राङ्गी लक्ष्मीदेवी नमोऽस्तु ते। श्रीशङ्कर उवाच। आकारादिक्षकारान्तं लक्ष्मीदेव्यास्तवं शुभं पठितव्यं प्रयत्नेन त्रिसन्ध्यं च दिने दिने पूजनीया प्रयत्नेन कमला करुणामयी वाञ्छाकल्पलता साक्षात् भुक्तिमुक्तिप्रदायिनी। इदं स्तोत्रं पठेद्यस्तु शृणुयाच्छ्रावयेदपि। इष्टसिद्धिर्भवेत्तस्य सत्यं सत्यं हि पार्वती। इदं स्तोत्रं महापुण्यं यः पठेद्भक्तिसंयुतः तं च दृष्ट्वा भवेन्मूको वादी सत्यं न संशयः। शृणुयाच्छ्रावयेद्यस्तु पठेद्वा पाठयेदपि राजानो वशमायान्ति तं दृष्ट्वा गिरिनन्दिनी। तं दृष्ट्वा दुष्टसङ्गाश्च पलायन्ते दिशो दश। भूतप्रेतग्रहा यक्ष राक्षसापन्नगादयः विद्रवन्ति भयार्ता वै स्तोत्रस्यापि च कीर्तनात्। सुराश्च असुराश्चैव गन्धर्वा किन्नरादयः प्रणमन्ति सदा भक्त्या तं दृष्ट्वा पाठकं मुदा। धनार्ति लभते चार्तं पुत्रार्ति च सुतं लभेत्। राज्यार्थि लभते राज्यं स्थवराजस्य कीर्तनात्। ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः। महापापोपपापञ्च तरन्ति स्थवकीर्तनात्। गद्यपद्यमयी वाणी मुखात् तस्य प्रजायते। अष्टसिद्धिमवाप्नोति लक्ष्मीस्तोत्रस्य कीर्तनात्। वन्ध्या चापि लभेत् पुत्रं गर्भिणी प्रसवेत् सुतं। पठनात् स्मरणात् सत्यं वच्मि ते गिरिनन्दिनी। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु भक्त्या सम्पूजयेद्यस्तु गन्धपुष्पाक्षतैस्तथा। धारयेद्दक्षिणे बाहौ पुरुषः सिद्धिकाङ्क्षया। योषिध्वामभुजे धृत्वा सर्वसौख्यमयी भवेत्। विषं निर्विशतां याति अग्निर्याति च शीततां। शत्रवो मित्रतां यान्ति स्तवस्यास्य प्रसादतः। बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः। वैकुण्ठे च वसेन्नित्यं सत्यं वच्मि सुरेश्वरी। इति रुद्रायमले शिवगौरीसंवादे अकारादिक्षकारान्तवर्णग्रथितं श्रीकमलास्तोत्रम्।